प्रभवानि विष्णुसंवत्सराणां मध्ये मङ्गलः अस्मिष्टे रोहिणां संवत्सरे उत्तरायणे शिशुऋतौ माघमासे शुक्लपक्षे दशम्यां बुधौ वासरः वासरस्तु मङ्गलवृद्धान्विता भृगुवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं निर्विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्री कृष्णश्री परमेश्वर प्रीत्यर्थम् यजमानस्य विष्णुगोत्रोद्भवस्य यजमानस्य नामधेयस्य राजेश नामधेयस्य धर्मपत्न्याः कलश्रीनाम्याः निष्कर्यहानाम्याः दासे घोडानामधेयस्य जिजम्बानाम्याः श्रीनिवास नामधेयस्य शिवकुमार्याः सूर्यकिरणकिरणमधेयस्य आभरणानाम्याः सर्वेषां सह कुटुम्बानाम् अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्ट काम्यार्थ सिद्ध्यर्थं लक्ष्मी कटाक्ष सिद्ध्यर्थं मम जन्म अभ्यासात् जन्म प्रभृति एतत् क्षण पर्यन्तं महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी विजयकाली अनुग्रह प्रसादेन मम इह जन्मनि जन्मजन्मनि जन्मान्तरेषु सकलविध कृत क्षय विमुक्ति द्वारा महाकाली अनुग्रह सिद्ध्यर्थं बाल्ये वयसि कौमारे वार्धकेषु जाग्रत स्वप्न सुषुप्ति अवस्थासु मनो वाक्कायैः कर्मेन्द्रिय ज्ञानेन्द्रिय